ఆకాశవాణి. ప్రముఖ కవి డాక్టర్ సి నారాయణ రెడ్డి గారి రామప్ప సంగీత రూపకం ఆధారంగా రూపొందిన సంస్కృత నాటకం నాగిని. రచన డాక్టర్ అయాచితం నటేశ్వర శర్మ. ఇందలి పాత్రలు పాత్రధారులు: గణపతి దేవుడు డాక్టర్ ముదిగొండ అమరనాథ శర్మ, రుద్రసేనాని శ్రీ రంగి సత్యనారాయణ, జాయపసేనాని శ్రీ మడిపల్లి దక్షిణామూర్తి, చంద్రభూషణ్ డాక్టర్ అయాచితం నటేశ్వర శర్మ, నాగిని జలంధరాదేవి. ఇంకా ఇందులో సందర్శకుడు డాక్టర్ భాగవతుల లక్ష్మణాచార్యులు, ప్రథమ కవి డాక్టర్ జిఎం రామశర్మ, ద్వితీయ కవి శ్రీ అష్టకాల రామ్మోహన్, ప్రథమ శిల్పి డాక్టర్ కె ఆంజనేయులు, ద్వితీయ శిల్పి శ్రీ నిర్మల సిద్ధరామేశ్వర శర్మ, భటుడు శ్రీ మరుమాముల వెంకటరమణ శర్మ, ద్వారపాలకుడు శ్రీ భీమ్సేన్ మూర్తి. నిర్వహణ శ్రీ అద్దంకి శ్రీరామ్ కుమార్. సహకారం శ్రీ ముత్తోజు సత్యనారాయణ. यो हि अव्याजदयादृगञ्चल नटत्साम्राज्य सम्पादित यो हि अव्याजदयादृगञ्चल नटत् साम्राज्य सम्पादित श्रेयश्री विभवैक जीवन लसत् श्रीकाकतिक्ष्मापतिः सोऽव्यात् अव्यय भव्यकाव्य रचना व्यग्रोणिमाद्यष्टभिः सर्वं चापि चराचरात्मक जगत् श्रीरामलिङ्गेश्वरः श्रीरामलिङ्गेश्वरः. श्रीमत्काकतिवंशसिन्धुशशिनां शौर्योज्ज्वलद्भूभृतां श्रीमत्काकतिवंशसिन्धुशशिनां शौर्योज्ज्वलद्भूभृताम् अक्षय्यप्रदनित्यदीप्तसुयशो राजत्सु सौख्यप्रदः आरामादिकलात्मसम्प्रविलसन्निर्माणदीक्षायुतान् विश्वक्षेम सदाशयात्मक नृपान् अव्यात् शिवो भूतिभिः अव्यात् शिवो भूतिभिः अव्यात् शिवो भूतिभिः. अहो विचित्रशिल्पकलानिलयः खल्वयं भगवतः श्रीरामलिङ्गेश्वरस्य आलयः. पाषाणेषु सुमप्रसूतरुचिरश्रीरामदेवालय श्रीलीला नवशिल्पकान्तिमयहेला विकासोज्ज्वला येष्वन्तर्हृदयानिवासमभवन् नव्यानुरागैः सदा శ్రీరామాలయశిల్పవైభవమహో స్వర్లోకశోభామయం. అహో శిల్పకళానిలయः ఖల్వయం రామప్పదేవాలయः పాదపనివేశమాత్రేణైవ మాం ఆకర్షతి. నక్షత్రాకృతాయం వేదిక స్వకరైర్జలదానాహ్వయతీవ పరిదృశ్యమానం మందిరగోపురాగ్రం శిరశ్చాల్యమానాః చతుర్దిక్షు పాదపశాఖాః మనసి గంధం విలేపయతీవ. मलयमारुतः। आलयान्तरं प्रविशामि। मुकुरा इव भवन्ति आलयस्तम्भाः, तेषु प्रतिबिम्बिता इव अद्भुतसौन्दर्यरूपिण्यः अप्सरसः। कलानिवहस्यास्य मन्दिरस्य निर्माणकालः अवेद्यः। मन्दिरस्यास्य पुरतः कियन्ति वसन्तानि बृन्दगानानि कृतानीति केनापि वक्तुं न शक्यते। अस्मिन् गर्भालये कियत्परिमाणं कालं कर्पूरज्वालेव प्रज्वलितमिति केनापि वक्तुम् अशक्यमेव। गाधेयं कतिवर्षपूर्वमभवत् किं ह्योऽद्य वा सम्भव वाद्योद्भूतमहो कलालयमिदं प्राचीनशिल्पाकरम्। एतान् दृष्ट्वा अचेतनैः साम्यं को वा भावयति? येन केनापि अपरविधात्रा स्वीयहस्तकलाचातुर्येण एतानि शिल्पानि अमृतत्वम् अमरत्वं च प्रापितानि। येन केनापि महाशिल्पिना येभ्यः पाषाणेभ्यः सूत्राणि साधयित्वा तेषु स्वराणि उपनिबद्धानि। मृत्तिकागतानि मौनस्थगितानि पाषाणानि कुत्र? नेत्रेषु तपनीयाः काङ्क्षाभिः अनुपहतकान्तिभिः आलप्यमानस्वागतगीतकाभिः समञ्चिताः एते पाषाणाः कुत्र? एताः केवलपाषाणाः न भवन्ति। पाषाणाः न सविलाविदारणविधौ जाताः तरङ्गा इमे प्राप्ताकारसुवर्णरत्नसरिणिः नैते तरङ्गाः खलु। बहुविचित्रेषु एतेषु शिल्पेषु कं पश्यामि? एकैकं शिल्पम् एकैकस्य जीवितस्य प्रतिबिम्बम्, एकैकस्य सृष्टिरहस्यस्य मधुरं व्याख्यानं, मतसौन्दर्ययोः कृतपाणिग्रहणस्थानमिदम्। आवेश आलोचने एकत्र परिष्वङ्गे निबद्धः स्वप्नलोकोऽयम्। पूर्वकालिकाः पुराणगाथाः शास्त्रं मतञ्च सर्वाश्च कलाः स्वीये हृदय निक्षिप्ताः ते आत्मलोचनैः दर्शनयोग्याः। अहो विचित्रशिल्पाः मदनपरवशाः मदिराक्ष्यः पूजानृत्यकारिण्यः स्त्रियः नागाभरणधारिण्यः नागाङ्गनाः नागनृत्यञ्च सर्वतो मार्दङ्गिकाः सर्वत्र परिभ्रमन्तो मार्दङ्गिकाः मृदङ्गाः मृदङ्गाः। नाट्यदेवता चरणपिनद्धकिङ्कणीषु सुप्यमानं लयब्रह्माणम् उत्थापयन्तो तव मृदङ्गाः एव एते अपरभृङ्गाः एव। तस्मिन् अधिष्ठितो नन्दीश्वरः तस्य नेत्रकान्तिषु तपस्तेजो विराजते। तस्मिन् अधिष्ठितो अगजा मनोहरः आत्मलिङ्गरूपेण बहिराकृतिं प्राप्तैव दृश्यते। अलसमध्यान् मंदगमनान् स्मारयति गजसरणिः एकत्र, कलहंसिका एकत्र। तत्र सिंहद्वारवदनस्य पार्श्वयोः मदनिका अनुपहतनवमधुज्वालिका। तासां प्रति तनुर्धनुः, तासां प्रति करशरः। कियता लावण्येन प्रतिभातीदं मदनिकाशिल्पम्। अस्याः मदनिकायाः कर्णकुण्डले विकसितपद्मपरिणामे चेलाञ्चलकरप्रसारितायाः अस्याः सुन्दर्याः नेत्रपुटेषु परिभ्रमतां तरुणलज्जां व्याख्यातुं तत्र भवान् व्याख्यातृशिरोमणिः महामहोपाध्यायः मल्लिनाथसूरिरेव शक्नोति। मुकुरवीक्षणेन अस्याः मोहनाङ्ग्याः कण्ठप्रदेशे उद्भूता लावण्यरेखा सौन्दर्यपराकाष्ठां सूचयति। केयं सुधाब्धौ झटित्युत्पतित तरङ्गोपम मध्यमा मध्यप्रदेशेन भाति। उभयोः हस्तयोः द्वौ सर्पौ। यौवनात्शये तौ सर्पौ वेणीरिव बभ्रम्यकराभ्यां गृहीता किम्? अहो, शिरसि भुजङ्गः, पादयोरथः अन्यः फणीन्द्रः। केयं ललना? निस्संशयेन इयं नागाङ्गना, नागिनी नामधेया। महाशिल्पस्यास्य दर्शनेन मयि निद्राणाः संस्कारपरम्पराः समुत्तिष्ठन्तीव दृश्यन्ते। अस्याः नागिन्याः हृदये अन्या रागिणी सुप्ता भवेत्। शिलाप्रतिमायाः अस्याः अन्तरङ्गे अन्यत् कलाहृदयं गुप्तं भवेदिति मन्ये। कस्याः सुन्दर्याः चरितम् एतत् पाषाणस्य प्राणदानं कृतमिति केन वा गम्यते? अहो, दृश्यन्ते मयि संस्कारचतुरन्तयानानि, श्रूयन्ते च ऊहाकल्पितमनुष्याणाम् अहो इति शब्दाः। इन्द्रधनुरिव रमणीयानुभूतिः। काचित् कान्तिरशेषरश्मिसहिता किञ्चिन्महासौरभं दुग्धं स्वादुतरामृतैकफलदञ्च अङ्गानि सर्वाणि मे स्वस्थानं विगतानि जीवलतिका विद्युल्लतानर्तनं मोदादर्शकतां जगाम कुतरे नव्यानुभूतिर्मयी। अहं कुत्र असि? किं भाषयत? काकतीयसाम्राज्ये वा? गणपतिदेवस्य आस्थाने वा? महान् आह्लादः सञ्जायते मम मनसि। तरङ्गेषु गच्छन्निव स्वप्नसीम्निवसे। तरङ्गेषु, स्वप्नेषु, तरङ्गाः, स्वप्नाः, तरङ्गः, स्वप्नः। శ్రీ స్వయంభూనాథ దేవ శ్రీపాద పద్మారాధక బహుపరాక్ బహుపరాక్ పరబల సాధక బహుపరాక్ బహుపరాక్ ప్రత్యక్ష ప్రథమ సుగుణావతార బహుపరాక్ బహుపరాక్ లాట చోళ కటక సూరకార బహుపరాక్ బహుపరాక్ కదన ప్రచండ బహుపరాక్ బహుపరాక్ చలమర్తిగండ బహుపరాక్ బహుపరాక్ శ్రీమన్ మహామండలేశ్వర బహుపరాక్ బహుపరాక్ కాకతీయ పుర పురాధీశ్వర బహుపరాక్ బహుపరాక్ దిగంతరాళ విశ్రాంత కీర్తే బహుపరాక్ బహుపరాక్ కాకతీయ గణపతి దేవ చక్రవర్తిన్ బహుపరాక్ బహుపరాక్ కాకతీయ గణపతి దేవ చక్రవర్తిన్ బహుపరాక్ బహుపరాక్. యదుదయ కృతచేతో రింఖణ సింహణో యత్ యదుదయ కృతచేతో రింఖణ సింహణో యత్ చటుల సుభట ధాటీ దత్తభంగః కళింగః అపి చ యదుపసేనా జీవినౌ లాటగౌడౌ గణపతి నృపతేర్యః శ్లాఘతే విక్రమాయ గణపతి నృపతేర్యః శ్లాఘతే విక్రమాయ. ప్రస్థానే తస్య వాజివ్రజఖురదళితాదుత్థితా భూమిభాగాత్ భాతి స్ఫీతానుకూల ప్రసుతపవనతో ధూళిరగ్రే వ్రజంతి పృథ్వీ తేనానువేలం నిఖిలనయ విదా రక్షితా తత్ప్రియార్థం తద్వైరిక్షోణిపాలాన్ స్వయమివ రభసా హంతుమగ్రే ప్రయాంతి. ఐభో సభాసదః సావధానా భవంతు. భోః అమాత్యవర్యాः సేనాపతయः సభాసదశ్చ అస్మత్కళింగదేశ దిగ్విజయానంతరం అయమేవ తావత్ ఆస్థానసభా సమావేశः. సందర్భేస్మిన్ అస్మజ్జైత్రయాత్రాముద్దిశ్య ఆస్థానకవీనాం అభినందన కవితాగానం ఆహ్లాదకరం. अद्य समस्तोऽप्यान्ध्रदेशः काकतीयानां छत्रच्छाया परिरक्षितो विराजते। व्यतीतः समरकालः। इदानीं तु सर्वे शान्तिमिच्छन्ति। राज्यविस्तरेण साकं कलापोषणमपि काकतीयानां ध्येयं। सन्दर्भेऽस्मिन् एकां वार्तां निवेदयामि। एकशीलनगरसीम्नि महादेवस्य मन्दिरनिर्माणाय रुद्रसेनानी वाञ्छति। अस्मिन् शान्तिकाले परमेश्वरस्य मन्दिरनिर्माणेच्छा अत्यन्तम् अभिनन्दनीया। मदीयः सङ्कल्पः प्रभूणाम् आमोदाय कल्पते इत्यहो मम महाभाग्यम्। प्रभूणाम् अभिप्रायः सत्यसमन्वितः। भगवतो रामलिङ्गेश्वरस्य देवालयनिर्माणमेव मम चिरवाञ्छितम्। प्रभूणां ज्येष्ठपितॄणां रुद्रदेवभूपतीनां निर्माणस्य सहस्रस्तम्भालयस्य अपेक्षया मदीयः सङ्कल्पः दिनकराय दीपशिखेव दृश्यते। रुद्रपाद, त्वदीयविनयवचनाय मोदामः। कलाशीलता न कदापि क्षयमेष्यति। कला तु नवनवोन्मेषिणी किल। अधुनापि सहस्रस्तम्भालयसमानसुन्दरमन्दिरनिर्माणकुशलिनः शिल्पिनः सन्तीत्येव मम विश्वासः। प्रभो, मन्दिरनिर्माणाय मतसौन्दर्ययोः मेलनम् आवश्यकम्। प्रभूणां भावपादाः गजसैन्याध्यक्षाः जायपसेनानि महोदयाः अस्मिन् आलयनिर्माण बृहत्कार्ये सर्वसमर्थाः इति मम विश्वासः। ते यदि अस्मिन् कर्मणि सिद्धाः भवन्ति तदा मम वाञ्छा फलिष्यति। रुद्रपाद, समीचीनमुक्तं भवता। अहमपि भवतां सूचनम् अनुमोदे। अस्मिन् विषये किमुच्यन्ते जायपवर्याः? धन्योऽहं। न प्रभूणामाज्ञां महासेनानेः आकाङ्क्षाञ्च उल्लङ्घितुम् इच्छामि। भवताम् अनन्यसौजन्येन गगनकुसुममपि साधयितुं प्रभवामि। सकलकलाभिज्ञैः जायपपादैः मदीया अभ्यर्थना अङ्गीकृता इति महान् मे प्रमोदः। अस्मिन्नवसरे किञ्चित् विज्ञापयितुमिच्छामि। जायपपाद, उच्यताम्। भवद्विरचितनृत्तरत्नावली मनोहराः नाट्यभङ्गिमाः एतस्मिन् मन्दिरे कुड्येषु संरचनीयाः, तदा महती शोभा वर्धते। अहो भाग्यं, महान् प्रमोदः। अत्यन्तम् उचितं खलु रुद्रसेनानेः सूचनं। जायप, अस्मिन् वनोद्देश एव योग्यस्थले मन्दिरनिर्माणाय अचिरमेव प्रयत्नः कर्तव्यः। अस्मिन् कार्ये सकलाधिकाराः भवते स्वायत्तीक्रियन्ते। रामलिङ्गेश्वरालयः अनुपमः भूयात्। एतन्मन्दिरशिल्पकला चालुक्यशिल्पकलापेक्षया समधिकसुन्दरो भवेत्। प्रभूणां शासनबद्धाः वयं। स्वामी यथा आज्ञापयति तथैव क्रियते। जायप, न पश्यति किं भवान्? रुद्रपाद, पश्यामि तत्र कञ्चन मानवाकृतिम्। महत्यस्मिन् विपिनवाटिकायां यः कोऽपि युवा दृश्यते। स किमपि गायन्नास्ते। तदन्तिकं गत्वा पृच्छामः। भो, कस्त्वं? प्रस्तरैः सह भाषसे किमर्थम्? देव, प्रस्तरेषु जीवनरहस्यान् अन्वेषयामि। मम वृत्तिरेषा। शिल्पिना अनेन भवितव्यम्। देव, अथ किम्? कस्तव नामधेयः? देव, चन्द्रभूषण इति नामधेयोऽहं शिल्पी। वत्स, अनुरूपस्तव नामधेयः। कीदृशी तव शिल्पकला प्रवीणता? देव, करतलामलकसमा मे शिल्पकला। वत्स, जानामि तव कलाचातुर्यं दर्शनेनैव। कस्य पुत्रो भवान्? तत्र भवन्तः शिवदेववर्याः महाशिल्पिनः मम जनकः। किमुक्तं? शिवदेववर्यस्य सुधः किं भवान्? भवत्पितृपादाः सहस्रस्तम्भालयान्तर्गतनन्दिविग्रहशिल्पी इति रुद्रपाताच्छ्रुतम् इतः पूर्वम्। महान् प्रमोदः। व्याघ्रस्य उदरात् व्याघ्र एव सञ्जायते खलु। चन्द्रभूषण, तव परिचयात् अदृष्टं पुरतोदृष्टमेव भाति। रुद्रसेनानिभिः अस्मिन् स्थले भगवतो रामलिङ्गेश्वरस्य आलयं निर्मापयितुं निश्चितमासीत्। मन्दिराय योग्यस्थलशोधने भवानपि सहकारं विदत्स्व। अयमेव अस्माकम् आशयः। चन्द्रभूषण, जायपसेनानिभिः अस्मिन् मन्दिरनिर्माणकार्यक्रमे मार्गदर्शनं क्रियते। प्रभुभिः समस्तोऽपि भारः तेषां शिरसि एव निक्षिप्तः। अहमपि यथाशक्ति सहकरिष्ये। भवता प्रधानशिल्पाचार्यत्वं स्वीकृत्य रामलिङ्गेश्वरालयकुड्येषु नृत्तरत्नावली ग्रन्थस्थ लक्षणानुसारं शिल्पानि रचितव्यानि। विशिष्य अस्मिन् महति कार्ये भवान् नियुज्यते। उभयमहासेनानिनोः आज्ञां परिपाल्य शिल्पानि विरचितुं यथाशक्ति यतिष्ये। परन्तु प्रभुपादाः मम योग्यताम् अपरीक्ष्यैव मयि समस्तो भारः निक्षिप्ताः इति मन्ये। न तथा शङ्कनीयं। त्वदीया शिल्पनिर्माणचातुरी एव भवद्विषये विश्वासं जनयति। प्रभूणां वचनेन अहं निरुद्धोऽस्मि। चन्द्रभूषण, पालम्पेटतटाकस्य अर्धयोजनदूरे एव मन्दिरनिर्माणं योग्यमिति अस्माकं सङ्कल्पः। यदाज्ञापयति देवः तथैवास्तु। तेषु नीलशिल्पेषु रसनेत्राणि लसन्ति। महाभागा, यदि मया सर्पोदयं न दृष्टो भवेत् भवान् सर्पदष्टो अभविष्यत्। अतीतः आर्यस्य महान् अपायः। हे सुन्दराङ्गी, का त्वम्? अहं पालम्पेटग्रामवासिनी सर्पपोषणकुलकन्या नागिनी नामधेयाहं। सर्पपोषणकेल्यादीना मम कुलं पोषणे रतम्। अहमेतं सर्पम् अन्वेषमाणा आगता। इदानीं मम हस्ते दत्तः आसीत्। एतस्याः ग्रामकन्यकायाः नामधेयसदृशं रूपरावण्यं विराजते। कियती सुन्दरता अस्याः युवत्याः। आर्या, भवन्तः आत्मन्येव किमपि भाषयन्तः तिष्ठन्ति। अहं तावत् गन्तुमुद्यहे। नागिनी, किञ्चित् कालं स्थीयतामत्र। त्वया सह भाषितव्यं किञ्चिदस्ति। आर्या, अहं तु ग्रामकन्या। अल्पजीविकया मया भवन्तः स्नेहभाषणं कर्तुमिच्छथ? नागिनी, भवती नाल्पजीविका ग्रामकन्या, मूर्तिभूतसजीवशिल्पसुन्दर्यसि। भवतां भाषणं मया परमार्थतो न ज्ञायते। नागिनी, आस्यतामत्र। आर्या, भवतां नामधेयं ज्ञातुमिच्छामि। नागिनी, अहं चन्द्रभूषण इति नामधेयः। भवत्याः नागस्वरालापनपरवशः त्वया सह स्नेहमिच्छामि। आर्या, भवताम् अभिलाषानुसारम् अहं नागस्वरम् आलापितुं प्रभवामि। नागिनी, त्वम् अपरा नागदेवतेति मन्ये। नागस्वरालापनसमये त्वदीयतनुलावण्यं मामतीवाकर्षति। त्वं धन्या। आर्या, भवन्तः मृत्तिकारेणुसदृशां मां माणिक्यं मन्वन्ते। दिवाकरः अस्तं गच्छति। अहं तावत् गमिष्यामि मम गृहम्। अहो, नागिन्याः दर्शनात् प्रभृति मम हृदयः सानुरागो वर्धते। तस्याः लावण्यम् अतिलोकम् अद्भुतञ्च। तस्याः चारुतां किमु वा वर्णयामि। भोः, पूज्य जायपसेनानिनः आगमिष्यन्ति। स्वागतं प्रभुपादाय। ते कुत्र वसन्ति? इदानीं ते अत्र समागम्य शिल्पानि परिशीलयन्ति। महाशिल्पिन्, कियत्पर्यन्तं सम्पन्नं तव शिल्परचनाकार्यम्? देवा, एतावत् पर्यन्तं 20 शिल्पानि चित्रितानि। वेगेन प्रचलति निर्माणकर्म। सुन्दरं, बहु सुन्दरं। श्वः आगत्य सर्वाणि शिल्पानि पश्यामि। चन्द्रभूषण, इतः पूर्वं काचन युवतिरत्र सञ्चरिता प्रस्थिता, का सा? देवा, सा च पालम्पेटग्रामवासिनी सर्पपोषणवृत्तिमवलम्ब्य जीवति। नागिनी इति नामधेया युवतिः। सर्पपोषणवृत्तिर्नागिनी नामधेया भवतु। अहं प्रस्थास्ये। भवान् शिल्पनिर्माणे अप्रमत्तो भव। रे सर्पा, मुहूर्तं तिष्ठ, मा चला। अद्य मया चन्द्रभूषणार्यस्य सन्निधिं गन्तव्यमस्ति। यदि मम हस्तावलग्नो भवसि भवते मधुरं क्षीरं दास्यामि। नागिनी, भवत्याः नागस्वरेण आकृष्टः भवदन्तिकमागतवानस्मि। आर्या, अहमेवागमनाभिलाषिणी भवत्सन्निधिम्। अहं तु प्राकृतयुवतिः, भवांस्तु महाशिल्पी। नागिनी, भवदीयं सौन्दर्यं मामतीव आकृष्टचित्तं कुरुते। भवत्याः दर्शनेन विना अहं जीवितुं न प्रभवामि। आर्या, नोचितं तथा भणितुम्। आर्या, जायपसेनानि प्रभुपादैरारिष्टोऽहं कथये। ते भवद्दर्शनं काङ्क्षिणः निर्माणस्थले प्रतीक्षन्ते। सपदि आगन्तव्यं भवता। बाढम्, इदानीमेव आगमिष्ये। आर्या, अहं साधये। महाशिल्पिन् चन्द्रभूषण, त्वया विरचितानि शिल्पानि द्रष्टुमिच्छामि। देवा, पश्यन्तु, इमान्येव सुन्दरशिल्पानि। इदं प्रेङ्खणलास्यम्, इदं तावत् पेरणम्। सुन्दरं पश्यामि। इदं तु रासकं भवितव्यम्। नर्तयञ्चः षोडशनायिकाः अतिरमणीयतया चित्रिताः। देवा, इदं तु चिन्तुनृत्यम्। वत्स, उभययोः पार्श्वयोः वाद्यमानाभ्यां मृदङ्गाभ्यामेव ज्ञायते यदिदं चिन्तुनृत्यमिति। इदं चारणं खलु। अधिकमनोज्ञं राजते। अत्यन्तसुन्दरतया चित्रितानि सर्वाणि शिल्पानि। देवा, मम शिल्परचना भवदामोदपात्रं भवतीति महदे प्रमोदाय भवति। वत्स, शिल्पनिर्माणे कृतश्रद्धो भूत्वा अतिलोकरमणीयानि चित्रितव्यानि त्वया शिल्पानि। देवा, भवतां सौजन्येन वर्धितः यथाशक्ति कर्तुं प्रयते। रे भावा, अस्मत् शिल्पाचार्यस्य मनस्सरणिः परिणता इति भावयामि। रे, परिहससि वा? सत्यं वदामि। अयं महाभागः घोषयुवतिं यदा दृष्टवान् ततः तस्यामनुरक्तः इति भावये। रे भावा, भवदुक्तं परमसत्यं। महाशिल्पी पल्लीययुवत्याः नागिन्याः सौन्दर्याय मुग्धः तामेव स्मरन् अतिरमणीयानि शिल्पानि रचयति। नन्दिकेश्वरस्य भगवतः शिलाविग्रहः तेन 15 दिनाभ्यन्तरे एव रचिता इति मे महदाश्चर्यम्। रे शिल्पिनौ, किमर्थं परिहसथ? चन्द्रभूषणः कुत्र? देवा, किमपि नास्ति। अयं महाशिल्पी अत्रैव अस्ति। भवतु, अहं भाषये। कुर्वन्तु भवदीयं कर्म। एष महाशिल्पी चन्द्रभूषणः कस्याञ्चित् युवत्याम् अनुरक्तः स्वीयं वृत्तिं विस्मरतीति मन्ये। आर्या, भवद्विरचितानि शिल्पानि द्रष्टुं समुत्साहिनी अहम्। नागिनी, त्वत्सौन्दर्यापेक्षया एषां शिल्पानां सौन्दर्यम् अधरीकृतम्। आर्या, जायपसेनानि प्रभुपादाः आगच्छन्ति। अहं तावत् साधयामि इतः। नागिनी, कुतो भयं? स्थीयतां, नभिः कार्या। महाभागा, नाहमत्र स्थातुं युक्तं, निष्क्रमामि। महाशिल्पिन्, भवान् सविलासे दृश्यते धुना। देवा, इदानीं किल रमणीयः सन्ध्याकालः। अस्मिन् समये मम मनः उल्लसति। चन्द्रभूषण, अलं तव परिहासजल्पनेन। भवान् युवतिप्रेम्णा परवशो भूत्वा शिलारचनकार्ये प्रमत्त इति मन्ये। देवा, कलाहृदयानां शिल्पिनाम् उत्प्रेरणं सौन्दर्यमेव खलु। तदेव मया आराध्यते। मधुरवाग्विलासेन कामप्रवृत्तिं वर्धयसे महाशिल्पिन्। इदं तु तव कलङ्का एव। देवा, क्षम्यताम्, अहं न तादृशः कामी। ग्रामकन्यका नागिनी अपूर्वसौन्दर्यवती भासते, तामहम् आराधयामि। अलमलं तवातिजल्पितेन। भवान् नागिनीं विस्मरतु। इदमेव मम अनुल्लङ्घ्यं शासनम्। उपरि भाति कठिना इव किन्त्वन्तः सुधामयाः प्राणधारिमनुजेभ्यो निरतं बहुरमणीयाः उपरि भाति कठिना इव किन्त्वन्तः सुधामयाः प्राणधारिमनुजेभ्यो निरतं बहुरमणीयाः। महता प्रयत्नेनापि अद्य न किञ्चिदपि शिलारचनकर्म कर्तुमुत्सहे। नागिनी विरहात् समस्तमपि मम शून्यमिवाभाति। शासनबन्धान् विच्छेद्य नागिनी दर्शनं कर्तुमिच्छामि। हे नागिनी, आगच्छ, मां शिल्परचनायै प्रेरय, तव नाट्येन मामुद्दीपय। आर्या, भवन्तः अन्तरङ्गे एव किमपि प्रलपन्तो वर्तन्ते। अहम् आगतास्मि, आज्ञापयतु भवान्। भवती किं करोमि? नागिनी, तव दर्शनाभावात् मयि व्युत्पन्नं नैराश्यं मामतीव बाधते। त्वं पुनरेकवारं नर्तय। त्वदीयनर्तनेन लावण्येन अहम् उद्दीप्तः सन् शिल्पकलासृजनकर्मणि निरतो भविष्यामि। यदार्यस्य रोचते तदेव करोमि। नागिनी नृत्यतां, सरागिणी नृत्यतां, सोल्लासं नृत्यतां, सोद्भासं नृत्यतां। नागिनी नृत्यतां, सरागिणी नृत्यतां, सोल्लासं नृत्यतां, सोद्भासं नृत्यतां। हे नागिनी, अद्य तव नाट्यप्रदर्शनेन धन्यजीवी सञ्जातोऽहं। त्वामेव मनसि कृत्वा शिल्पानि विरचयामि। त्वयि नागदेवता प्रत्यक्षीभूता विराजते। त्वं न केवला मानुषी नारी, त्वं प्रत्यक्षदेवतासि। आर्या, बद्धाहं भवदनुरागे, भवदभिलाषानुसारं नाट्यं करोमि। देवा, अभिवादये। भो, कस्त्वम्? अहं रामलिङ्गेश्वरालये शिल्पकारः। देवाय किञ्चिन्निवेदयितुम् आगतोऽहम्। उच्यतां, को वा विशेषः? देवा, महाशिल्पी चन्द्रभूषणः ग्रामयुवत्या नागिन्या सह अनुरागपरवशः एकमपि शिल्पं न रचयति। तस्य मनः नागिन्यामेव लसते। तामेव शिल्परूपेण विरच्य मन्दिरसिंहद्वारे स्थापितुम् इच्छति। इतः परं देवप्रमाणम्। अतिक्रान्तसमुदाचारः अस्य महाशिल्पे दुष्यते। मत्सहनपरीक्षां कुरुते अयं मन्दभाग्यः। शिल्पिन्, त्वं गच्छ, अहमिदानीम् आगमिष्ये। बाढम्। महाशिल्पिन्, किमियं विश्वामित्रसृष्टिरचना? देवा, क्षम्यताम्, इदम् अपरूपं कलाखण्डं मया निर्मितं। गच्छतां भोः, इयं भङ्गिमा नृत्तरत्नावल्या निबद्धा वा? इयं भङ्गिमा शास्त्रग्रन्थेभ्यः अतीत्य अनिर्वचनीयशोभया विराजिता देवा। परमपवित्रे रामलिङ्गेश्वरस्य मन्दिरे एतां कामभावना प्रेरितां शिल्पाकृतिं स्थापयितुमिच्छति भवान्। इदं तु न क्षमार्हम्, इदं तु न क्षमार्हम्। प्रभवः क्रोधपरवशाः भाषयन्ति। मम निवेदनं प्रशान्तचित्तेन गृह्णातु। इयं नागिनी न पामरकन्या, इयम् अपरूपलावण्यवती देवता सदृशा। इमाम् अस्मिन् मन्दिरे विग्रहरूपेण स्थाप्यते चेत् शोभामयं भवति। अलमलं व्यर्थभाषणेन इमं कामिनीशिल्पं क्षणमात्रमपि अत्र स्थापितुं नोत्सहे। रे, उत्थाप्य तामिमं शिल्पम् अस्मात् प्रदेशात्। देवा, इमं विग्रहं कृपया मा उत्थापयन्तु, अत्रैव तिष्ठतु। विग्रहमिमं विना न जीवयिष्येऽहम्। वाचाला, अलमतिप्रसङ्गेन शासनतिरस्कारः न क्षन्तव्यः। कोत्र भो, बध्यतां चन्द्रभूषणः। देवा, मयि प्रसन्नो भव। नागिनीशिल्पं नोत्थापयन्तु, मम जीवनसदृशमिदम्। देव, चन्द्रभूषणार्यं विमुच्य मां बध्यताम्। अहमेव दोषिणी, आर्यस्य दोषो न भवति। रे भटा, इमाम् उत्थाप्य गृहं प्रेषयन्तु। चन्द्रभूषणः एकशिलानगर कारागृहे बन्दीक्रियताम्। यदाज्ञापयति देवः। रे भाव, चन्द्रभूषणमहाशिल्पेः कारागृहबन्धनात् प्रभृति मम सर्वाणि दुःशकुनानि अनुभूयन्ते। रे भाव, सत्यं। ममापि दिवसत्रयात् रात्रौ निद्रा नागच्छति। यदि सुप्तश्चेदहं स्वप्ने दुःशकुनानि घटन्ते। रे, यदुक्तं भवता तदत्यन्तं यथार्थं वचनं। स्वप्ने सर्पाः दृश्यन्ते। मम अतीव भीतिः सञ्जाता। झटिति अहं जागृतः भयात्। स्वप्ने मम हस्तेऽपि सर्पः दृष्टः। इतः सर्पाः, अन्यत्रापि सर्पाः, सर्वं सर्पमयं सञ्जातम्। देवा, परित्रायतां परित्रायतां। जायप, के इमे आर्ताः? देव, दिष्ट्या रामलिङ्गेश्वरालय निर्माणशिल्पिनः आगता। भो, किमर्थमागताः? देवा, चन्द्रभूषणमहाशिल्पेः कारागृहबन्धनात् प्रभृति अस्माकं कष्टानि सञ्जातानि। सर्वत्र सर्पाः प्रचलन्तः शिल्पनिर्माणकार्ये अवरोधं कल्पयन्ति। देव, अस्माकं शिल्पनिर्माणसामग्र्याम् अपि सर्पाः दृश्यन्ते। जायप, किमिदं वैपरीत्यं? देव, चन्द्रभूषणमहाशिल्पिनः दुर्बुद्धे दुष्प्रभावमिदं। सः नागिनी इति काञ्चन ग्रामयुवतिम् अनुसरन् तामेव अनुरज्य इत्थं प्रवर्तते। इदं तु नोचितं महाशिल्पिनः चन्द्रभूषणस्य सद्यः अस्य विपदप्रतीकारः कर्तव्यः। यदा ज्ञापयति देवः। रे, सपदि सा नागिनी आनीयतामत्र। बाढम्। भोः, अर्धमतीतं रात्रेः। इदानीमपि कुतो आलापः? सुप्यताम्। नागिनी विरहेण निद्रा नागच्छति। प्रयत्नं करोमि, किन्तु न शक्नोमि निद्रां लब्धुं। मम पुरतः सा नागिनी प्रलापिनी लासिनी तिष्ठतीव दृश्यते। भोः। भोः, सर्वमिदं तव भ्रान्तिमूलम्। अत्र नागिनी नास्ति, योगिनी नास्ति। सुप्यतां शीघ्रम्। आर्य आर्य, इतः इतः। नागिनी, कथं वा तवागमनं सञ्जातमत्र? आर्य, उच्चैः मा भाषयन्तु। अहं त्वां नेतुम् आगतवती। रहस्यमार्गेण मया सह भवद्भिरागन्तव्यम्। कल्याणी, अयुक्तमिदं भीरुरिव गन्तुम्। आर्य, यदि भवान् अत्रैव तिष्ठन्ति तदा श्वः वा परश्वः वा मरणशिक्षा पाल्यते। भवता विना नाहं जीवितुं समर्था। अहमपि मरिष्ये। शान्तं पापं, शान्तं पापं। न वक्तव्यं कल्याणी। तथा यद्वा भवतु, भवत्या सह आगमिष्ये। प्रभो प्रभो। रे, किमर्थम् आगतस्त्वं? देवा, ह्यः रात्रौ कारागृहात् रहस्यमार्गेण चन्द्रभूषणमहाशिल्पी निर्गतः। रे, न लज्जसे किम् एतां वार्तां निवेदयितुं? कथमेतत् सञ्जातम्? श्रूयतां देवपादः। अर्धरात्रौ ग्रामयुरतिः नागिनी कारागृहे रहसि प्रविष्टा तं नीत्वा बहिर्निर्गता। रे, मम वचनेन सेनापति आज्ञापनीयः। सपदि आश्विकै सैनिकश्च अन्विष्य तौ उभौ पुनः बन्धनीयौ इति। यदाज्ञापयति देवः। देव, इमावत्र बन्दीकृतौ दोषिणौ नागिनी चन्द्रभूषणौ। चन्द्रभूषण, कुत इदं साहसं कृतं त्वया? देव, नागिनी मम प्राणसदृशा। तया विना अहं न जीवयिष्ये। अलं तावदनुचितभाषणेन। त्यज्यतां भवान् नागिनी साहचर्यम्। इदं तु तव विनाशाय भवेत्। देव, अहं दोषिणी, क्षम्यताम्। रे दण्डनायक, अद्य रात्रौ तृतीययामे अस्या पापिन्या नागिन्या शिरच्छेददण्डनं भवेत्। देव, कृपां विधास्यतां मयि, दण्डनं मा कुरु। हा नागिनी, मां विहाय लोकान्तरं गमिष्यसि वा? कथमहं जीवामि त्वया विना? कृपां करोतु देवः। नागिनी नागिनी। चन्द्रभूषण, अलं तव रोदनेन। नागिन्याः मरणदण्डनौ तथ्यम्। रे कस्तत्र? देव, अयम् आगतोऽस्मि। रे कुतस्तन्नागस्वरालापः? देव, यः कश्चन नागरिकः नागस्वरमालपन् वीध्यामटति। एतादृशध्वनिरेव मया स्वप्ने अनुभूतः। नागिनी सदृशा दृष्टा नागस्वरेणालापं कृतवती। मया स्वप्ने भगवान् नन्दीश्वरो दृष्टः, मामुद्दिश्य सम्भाषितोऽभूत्। तेनादिष्टोऽहं नागिनी पामरस्त्री सदृशा न भवति, सा तु साक्षान् नागदेवतैव, सा तु साक्षान् नागदेवतैव। तस्याः विषये भवता अपराधं कृतमरणदण्डनेन ममादेशात् सामोचनीया चन्द्रभूषणेन सह इति स्वप्नवृत्तान्तमिदं मम मनसि आलोचनीयं सञ्जातं, मम मनसि आलोचनीयं सञ्जातम्। हे भट, त्वम् इदानीमेव कारागृहं प्रतिगत्वा मम वचनात् सा नागिनी मरणदण्डनात् मोचितव्या। अनन्तरं नागिनी चन्द्रभूषणौ अत्र आनेतव्यौ। देव, तथैव क्षिप्रं गमिष्यामि। नागिनी, सम्पन्नमिदानीं तव विग्रहस्य संरचनं। मदीयः स्वप्नः फलितः। आर्या, नेयं प्रतिमा केवला, इदं तु महच्चित्रम्। अहं तावदेतस्याः प्रतिमायाः पुरतः स्थातुमपि न योग्या भवामि। नागिनी, किमिदमाश्चर्यं? भवती कारागृहात् मोचिता किं? मरणदण्डनात् विमुक्ता किं? महान् मे प्रमोदः। तवानुरूपिणी एषा शिला प्रतिमा मम शिल्परचनाकलायाम् अग्रस्थानीया शोभते। एतां प्रतिमां रामलिङ्गेश्वरालयस्य सिंहद्वारे स्थापितुमिच्छामि देवादेशेन। आगामिनि पूर्णिमायां रामलिङ्गप्रतिष्ठामहोत्सवः अत्यन्तवैभवेन प्रचलिष्यतीति प्रभुभिः उक्तं किल? अस्मिन् महोत्सवे त्वां मां च अभिनन्दन्ति महाराजः। धन्याहमार्या, मम जीवनं सार्थकं सञ्जातम्। देव, इमावत्र नागिनी चन्द्रभूषणौ। महाशिल्पिन् चन्द्रभूषण, त्वया अनर्घाणि शिल्पाणि विरचितानि। तव शिल्परचनाचातुर्येण रामलिङ्गेश्वर आलयशोभा संवर्धिता दृश्यते। अत्यन्तम् अभिनन्दामि तव प्रतिभाय। नागिनी, त्वमपि धन्या। भगवतो रामलिङ्गेश्वरस्य सन्निधाने इदानीं तव नृत्यकलाप्रदर्शनं सर्वजनामोदं भवेत्। स्वामिसन्निधौ नर्तनेन जन्म सार्थक्यं करोति। देव, धन्यास्मि। मम नृत्यकला भगवदाराधनाय एव। भगवतो रामलिङ्गेश्वरस्य कृपाम् अभिलषति मम नृत्यकलाम् इदानीं भगवच्चरणकमलयोः समर्पये। जय रामलिङ्गेश्वरा, जय देव परमेश्वरा, जय रामलिङ्गेश्वरा, जय देव परमेश्वरा। शिरो दिव्यचन्द्रमाधर गरळपालगनीलकन्धर वितरमयि ते दयां स्वामिन् सार्थकं कुरु जन्म सुचिरम्। भूषणास्तव भुजङ्गाहो भीषणाख्यो हारास्ते नागभूषण दयां कुरु भो मृत्युभीषण कृपां कुरु भो। लिङ्गलाञ्छन रूपधारिन् लीलयादरहासकारिन् तव सुधाधरहासकिरणाः भवतु भवसागरतरण्यः। तव मङ्गलपादरेणुमयाः काकतिराज्यपुण्यभूमयः धरन्तु नित्यं हिरण्यरागाः प्रसरन्तु सदा शोभनरेखाः, प्रसरन्तु सदा शोभनरेखाः, प्रसरन्तु सदा शोभनरेखाः। रुद्रसेनाने मनोहरं तावदस्याः नृत्यम्। देव, सत्यं। जायपपादकृत नृत्यरत्नावली नृत्यभङ्गिमाः प्रदर्शिताः। रुद्रसेनानि वचनं यथार्थं, ममापि एष एव मनोगतः। एताः नाट्यभङ्गिमाः मदीयग्रन्थे विनूत्न प्रकरण आविष्कुर्वन्तीति शुभमस्तु। जय जय रामलिंगेश्वर, जय रामलिंगेश्वर, जय जय रामलिंगेश्वर, जय रामलिंगेश्वर, जय जय रामलिंगेश्वर, जय रामलिंगेश्वर। మీరింతవరకు ప్రముఖ కవి డాక్టర్ సి నారాయణ రెడ్డి గారి రామప్ప సంగీత రూపకం ఆధారంగా రూపొందించిన సంస్కృత నాటకం నాగిని విన్నారు. రచన డాక్టర్ అయాచితం నటేశ్వర శర్మ. ఇందలి పాత్రలు పాత్రధారులు: గణపతి దేవుడు డాక్టర్ ముదిగొండ అమరనాథ శర్మ, రుద్రసేనాని శ్రీ రంగి సత్యనారాయణ, జాయప సేనాని శ్రీ మడిపల్లి దక్షిణామూర్తి, చంద్రభూషణ్ డాక్టర్ అయాచితం నటేశ్వర శర్మ, నాగిని జలంధరాదేవి. ఇంకా ఇందులో సందర్శకుడు డాక్టర్ భాగవతుల లక్ష్మణాచార్యులు, ప్రథమ కవి డాక్టర్ జిఎం రామశర్మ, ద్వితీయ కవి శ్రీ అష్టకాల రామ్మోహన్, ప్రథమ శిల్పి డాక్టర్ కె ఆంజనేయులు, ద్వితీయ శిల్పి శ్రీ నిర్మల సిద్ధరామేశ్వర శర్మ, భటుడు శ్రీ మరుమాముల వెంకటరమణ శర్మ, ద్వారపాలకుడు శ్రీ భీమ్సేన్ మూర్తి, నిర్వహణ శ్రీ అద్దంకి శ్రీరామ్ కుమార్, సహకారం శ్రీ ముత్తోజు సత్యనారాయణ. ఈ కార్యక్రమం ఆకాశవాణి హైదరాబాద్ కేంద్ర సమర్పణ.